अथ 15 सर्गः। ततः पञ्चवटीम् गत्वा नानाव्यालमृगायुताम् उवाच लक्ष्मणम् रामो भ्रातरम् दीप्ततेजसम् आगतास्म यथोद्दिष्टम् यम् देशम् मुनिरब्रवीत् अयम् पञ्चवटी देशः सौम्यपुष्पितकाननः सर्वतश्चार्यताम् दृष्टिः कानने निपुणो ह्यसि आश्रमः कतरस्मिन्नो देशे भवति सम्मतः रमते यत्र वैदेही त्वमहम् चैव लक्ष्मण तादृशो दृश्यताम् देशः सन्निकृष्टजलाशयः वनरामण्यकम् यत्र जलरामण्यकम् तथा सन्निकृष्टम् च यस्मिंस्तु समित्पुष्पकुशोदकम् एवमुक्तस्तु रामेण लक्ष्मणः संयताञ्जलिः सीता समक्षम् काकुत्स्थमिदम् वचनमब्रवीत् परवानस्मि काकुत्स्थ त्वयि वर्षशतम् स्थिते स्वयम् तु रुचिरे देशे क्रियतामिति माम् वद सुप्रीतस्तेन वाक्येन लक्ष्मणस्य महाद्युतिः विमृशन् रोचयामास देशम् सर्वगुणान्वितम् सतम् रुचिरमाक्रम्य देशमाश्रमकर्मणि हस्ते गृहीत्वा हस्तेन रामः सौमित्रिमब्रवीत् अयम् देशः समः श्रीमान् पुष्पितैस्तरुभिर्वृतः इहाश्रमपदम् रम्यम् यथावत्कर्तुमर्हसि इयमादित्यसङ्काशैः पद्मैः सुरभिगन्धिभिः अदूरे दृश्यते रम्या पद्मिनी पद्मशोभिता यथाख्यातमगस्त्येन मुनिना भावितात्मना इयम् गोदावरी रम्या पुष्पितैस्तरुभिर्वृता हंसकारण्डवाकीर्णा चक्रवाकोपशोभिता नातिदूरे न चासन्ने मृगयूथनिपीडिता मयूरनादिता रम्याः प्रांशवो बहुकन्दराः दृश्यन्ते गिरयः सौम्यफुल्लैस्तरुभिरावृताः सौवर्णैराजतैस्ताम्रैर्देशे देशे तथा शुभैः गवाक्षिता इवाभान्ति गजाः परमभक्तिभिः सालैस्तालैस्तमालैश्च खर्जूरैः पनसैर्द्रुमैः नीवारैस्तिनिशैश्चैव पुन्नागैश्चोपशोभिताः चूतैरशोकैस्तिलकैः केतकैरपि चम्पकैः पुष्पगुल्मलतोपेतैस्तैस्तैस्तरुभिरावृताः स्यन्दनैश्चन्दनैर्नीपैः पर्णासैर्लकुचैरपि धवाश्वकर्णखदिरैः शमीकिंशुकपाटलैः इदम् पुण्यमिदम् रम्यमिदम् बहुमृगद्विजम् इह वत्स्याम सौमित्रे सार्धमेतेन पक्षिणा एवमुक्तस्तु रामेण लक्ष्मणः परवीरः अचिरेणाश्रमम् भ्रातुश्चकार सुमहाबलः पर्णशालाम् सुविपुलाम् तत्र सङ्घातमृत्तिकाम् सुस्तम्भाम् मस्करैर्दीर्घैः कृतवंशाम् सुशोभनाम् शमीशाखाभिरास्तीर्य दृढपाशावपाशिताम् कुशकाशशरैः पर्णैः सुपरिच्छादिताम् तथा समीकृततलाम् रम्याम् चकार सुमहाबलः निवासम् राघवस्यार्थे प्रेक्षणीयमनुत्तमम् स गत्वा लक्ष्मणः श्रीमान् नदीम् गोदावरीम् तदा स्नात्वा पद्मानि चादाय सफलः पुनरागतः ततः पुष्पबलिम् कृत्वा शान्तिम् च स यथाविधि दर्शयामास रामाय तदाश्रमपदम् कृतम् स तम् दृष्ट्वा कृतम् सौम्यमाश्रमम् सह सीतया राघवः पर्णशालायाम् हर्षमाहारयत्परम् सुसंहृष्टः परिष्वज्य बाहुभ्याम् लक्ष्मणम् तदा अतिस्निग्धम् च गाढम् च वचनम् चेदमब्रवीत् प्रीतोऽस्मि ते महत्कर्म त्वया कृतमिदम् प्रभो प्रदेयो यन्निमित्तम् ते परिष्वङ्गो मया कृतः भावज्ञेन कृतज्ञेन धर्मज्ञेन च लक्ष्मण त्वया पुत्रेण धर्मात्मा न संवृत्तः पिता मम एवम् लक्ष्मणमुक्त्वा तु राघवो लक्ष्मीवर्धनः
तस्मिन् देशे बहुफलेऽन्यवसत्स सुखम् सुखी कञ्चित्कालम् स धर्मात्मा सीतया लक्ष्मणेन च अन्वास्यमानोऽन्यवसत् स्वर्गलोके यथामरः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 15 सर्गः।